आशो शुशानो मृतभो न भीमो घनाघनः शोभनचरितरीणां संक्रन्दनो निमिष एकभीरः शतगुंसेना अजयसाकमेन्द्रः संक्रन्दनेन निमिषेण धृषणायुकारेण दुचपनेन धृषुणा तदिन्द्रेण जयत तत्सह ध्वंजुधो नरैपुहसेन वृषासैपुहस्तैः सनिधङ्गे कृपसे सगुंसृषा सयुध इन्द्रो गणेन सगुंसिषति सोमपा बाहुशरदपुरधन्वा प्रतिष्ठाभिरता बृहस्पते परिदीयारते नरचोहामित्राम् अपबाधमानः प्रभञ्जन्सेनाः प्रमिळो जुषा जयन्स्माकमे कवितारथा नाम बलज्ञायस्तवीरः प्रवीरः सात्वान्वाजी सह माधौरः अभिवीरो अभिसत्वाचो जाजैत्रमीन्द्ररतमातिचकोविता गोत्रभिदङ्गो विदं वज्रबाहुं जयन्तमुद्मप्रमिडन्तमोजसा हिमगुं सजाता अनुवीरयमिन्द्रगुंसकायो अनुजगुंरवत्वम् अभिगोत्राणि सहसागाहमानोदयो वीरः शतमन्विरेन्द्रः दुशवनः पृष्ठनाकाटजूतस्माकगुं सेना अवद्रुपयुषो इन्द्राधन्नेरबृहस्पति दक्षिणा जनः पुरयेतु सोमः देवसेना नाम विभञ्जति नाञ्जयन्ति नाम ऋतो जन्तग्रह्म इन्द्रशविष्णु वरुणशिराग्नि आदित्या नाम ऋतागुसृतौ ब्रह्म महामनसा भुवनच्यवा नाम्भो देवा नाञ्जयतामुददाता उदरिकयमघमन्नायुधानि सुतना मामका नाम मनागुषे उद्वृतहन्वाजिनां वाजिनानि दृढानाञ्जयता जन्तुभोगाः स्माकमिन्द्रः समृते कुतजे कस्माकं जायिषवसा जयन्तोऽस्माकं वीरा उतरे भवन्तु माम् उदेवा अवताहवे भू अमीखाञ्चितं प्रतिलोभयन्ति गृहाणागन्यपे परेः अभिप्रेहि निर्गायश्लोकैरन्धेन मित्रा समसास चन्ताम अवसिता परापततरते ब्रह्मसगुं सिते गजान् मित्रां प्रपद्य स्वमामीखां कञ्चनोचितः प्रेता चेता नर इन्द्रो वः शर्मसुग्रावः सन्दुवाहवो नाद्रियाजता सता सौजासेना मरुतः परेखां विभेति न ओजसा प्रथमानाताङ्गूहतमसा प्रभृतेन जतामे अन्यो अन्यन्न जानन्न जत्रबालाः संवतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहते कलिते सर्मयजतो विश्वाः सर्मयजतो मर्माणि ते परमणा चादयामि सोमस्वाराजामृतेनानुसाम्ब क्रूर्वर्यो वरुणते कृणोतु जयन्तन्त्वानुदेवा मदन्तो उम्म बिभ्राट्बृहद्वितसौम्यं मध्वाज्जुर्दधन्नपतापविरुतं पादजूतो जो भविदकथुना प्रजाः उपभोगपुरुधा विराजते उदितञ्जातवेदसन्देवन्वहन्त्ये तवः दृशे विश्वाजसुरजं माजेना पावकदर्शा पुरण्यन्तञ्जनामन्तं वरुणपसति दैवा पतर्जो आगतगं रथेन सूर्यत्वचामजाजनगुं समञ्जाते तं प्रधायम्बेन चित्रं देवानाम् तं रतथा पूर्वथा विशते मता जेषतातिम्बरे खतुसर्विदं प्रतीचीनं मृजहन्तो हस्ते धूनिमा सुञ्जयन्तमनुया सुवर्धसे अयम्बेन शोधयन्वा ज्योतिजरायुधजसो विमाने इमं वागुसङ्गमे सूर्यशशिषुन्नभिरामतिभिरियन्ते चित्रं देवानामुदगादने कञ्चक्षुमित्रचपरुणस्याग्नेः आप्राद्या वा पृथिवे अन्तर्जगुंसो च आत्मा जगतदुभजा न इडाभिविदते तद्विद्वानरः सविता देव एतो अपि यथा जुवानो मसधानो विसञ्जगदभिपेयमनीखा जगदगजविद्रहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते पसे तरणिविश्वतरिसतो ज्योतिःकितसूर्यविश्वमाभासि रोचनं वा तसूर्यस देवतन्त्वन्महितं मध्याकटोर्विततगुं सञ्जभार जले दैत्यहरितः तदुदाताद्रात्रिवासतनुते सिमग्मयि तन्मित्रस्य वरुणस्याभिदुग्धे सूर्यो रूपं गिनते द्योरुपते अनन्दमन्यगृहपाजः गृहमन्यधरितः संभरन्ति प्रणमहामसि सूर्यपदादित्य महामसि सतो महिमापनसेद्धादेव महामसि वत्सूदि सर्वसा महामसि सत्रादेव महामसि मह्ना देवानामसुरः पुरोहितो विभुजोद्रिदाभ्यं त्रायन्द्र सूर्यभिषेदिन्द्रजभजदा वसूनि जाते जनमान ओजसा प्रतिभागन्नति भीम अद्या देवा उदितासु धनिरगुंहसः पितान्यवद्यात् तन्नो मित्रो वरुणो मामहन्तामदिदे सिन्धो पृथ्वीदेवः आगृतेन
वज्जा प्रतमानो निवेशयन्नमृतन्मृत्यञ्च हिरण्ययेन सविदार्थेन देवो जाति भुवनानि पश्यन्